एम आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका कामना झा। अद्यतन मुख्य वार्ताः। प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे भारतीय जनता पार्टी इति दलस्य नेतृत्वभूतस्य राष्ट्रिय जनतांत्रिक ग्रन्थि बन्धन सर्वकारस्य अद्य नववर्षाणि पूरितानि। भाजपेति दलेन केन्द्रे स्वकीये सर्वकारस्य नववर्षाणां पूर्तये अवसरे मई मासस्य त्रिंशत् दिनांकतः समारभ्य एकमासं यावत् जनसंपर्क अभियानं समारभ्यते। अस्य अभियान अन्तर्गतं भारतीय जनता पार्टी जून मासस्य त्रिंशत् दिनांकं यावत् सम्पूर्ण देशे विविध कार्यक्रमान् जनसभाः च आयोजयिष्यन्ति। जनपद विभाग निर्वाचन क्षेत्र चेत्यादीनां स्तरे विविध कार्यक्रमाः संचालिष्यन्ते। मासव्यापी कार्यक्रमे केन्द्रीय मन्त्रिणः भाजपा पदाधिकारिणः दलनेतारः च केन्द्र सर्वकारस्य नीतिनाम् उपलब्धिनां च प्रचारं करिष्यन्ति। प्रधानमन्त्रिणा नरेन्द्र मोदिना इत्यनेन उक्तं यत् नूतनं संसद भवनं प्रत्येकं भारतीयं गौरवान्वितं करिष्यति। एकस्मिन् ट्वीट सन्देशे मोदीवर्यः एकं लघु चलचित्रं प्रेक्षितवन्तः यस्मिन् प्रतिष्ठित भवनस्य किञ्चित् कानि छायाचित्राणि दृश्यन्ते। सः जनान् अनुरोधं कृतवान् यत् एतत् लघु चलचित्रे स्वस्वरे अन्तर्जाल माध्यमेन प्रसारं कुर्वन्तु, यत् तस्य विचारान् प्रसारयन्ति। अपि च सः जनान् हैशटैग माई पार्लियामेंट माई प्राइड इत्यस्य उपयोगं कर्तुं शक्यन्ते। राष्ट्रपतिः द्रौपदी मुर्मू वर्या संसद नवनिर्मित भवनस्य उद्घाटनं कारितुं लोकसभा सचिवालयं प्रति निर्देशं दातुं पीआईएल इति जनहित याचिकायां श्रवणं कर्तुं सर्वोच्च न्यायालयेन अस्वीकृतम्। न्यायमूर्ति जे महेश्वरी पीएस नरसिम्हा च याचिकात्रे अधिवक्तृणा जय सुकीन इत्यस्मै अवदत् यत् न्यायालयः याचिका किम् अर्थं कथं च कृता अस्ति इति जानति। संविधानस्य द्वित्रिंशत् अनुच्छेद अन्तर्गतं न्यायालयः याचनां श्रोतुं न इच्छति। जया सुकीन उक्तवान् यत् राष्ट्रपतिः नवसप्तति अनुच्छेदस्य अन्तर्गतं देशस्य कार्यकारी प्रमुख अस्ति, अतः राष्ट्रपति उद्घाटन समारोहे आमन्त्रिता भवितुम् अर्हति स्म, परन्तु यदि न्यायालयः याचिकायाः विषये विचारं कर्तुं न इच्छति तर्हि तस्य याचिकायाः निवृत्तेः अनुमति भवेत् इति सः अवदत्। रक्षामन्त्री राजनाथ सिंहः राजनैतिकदलानि तेषां नेतृन् च आग्रहं कृतवान् यत् ते संसद राष्ट्रपतिं वा कस्मिन्नपि विवादे सम्मिलितं न कुर्वन्तु। ह्यः ट्वीट सन्देशे सः सबलं प्रोक्तवान् यत् नूतनं संसद भवनं भारतस्य लोकतान्त्रिक संकल्पस्य चत्वारिंशत् उत्तरैकशतं कोटि भारतीय नागरिकाणां च आकांक्षाया सशक्त व्यजनरूपेण निर्मितम् अस्ति। अन्तर्राष्ट्रिय योग दिवसस्य पञ्चविंशति दिनानि शेषः इति बोधनाय अद्य प्रातः सिकन्दराबादस्य एनसीटी परेड क्रीडांगणे योग महोत्सवस्य आयोजनं भवति। आयुष मन्त्रालयस्य अन्तर्गतं मोरारजी देसाई राष्ट्रिय योग संस्थाने योग महोत्सवस्य आयोजनं करोति। अस्मिन् अवसरे तेलंगाना राज्यस्य माननीय राज्यपाल डॉ तमिलसाई सुंदर राजनः मुख्य अतिथि रूपेण उपस्थितः भविष्यति। आईपीएल इति क्रिकेट क्रीडायां ह्य अहमदाबाद नगरस्य नरेन्द्र मोदी क्रीडांगणे द्वितीय उपान्ति चक्र क्रीडायां मुंबई इंडियंस दलं द्विषष्टिधावनांकैः पराजित्वा गुजरात टाइटन्स दलं अंतिम क्रीडायां प्रविष्टम्। गुजरात टाइटन्स दलं चेन्नई सुपर किंग्स दलं रविवासरे सम्मुखी करिष्यति। इति वार्ताः।